श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। षष्ठः सर्गः रावणगृहावेक्षणम् सनिकामं विमानेषु विषण्णकामरूपधृत् सनिकामं विमानेषु विषण्णकामरूपधृत् विचचार पुनर्लङ्काम् लाघवेन समन्वितः विचचार पुनर्लङ्काम् लाघवेन समन्वितः सनिकामं विमानेषु विषण्णकामरूपधृत् विचचार पुनर्लङ्काम् लाघवेन समन्वितः आससादाथ लक्ष्मीवान् राक्षसेन्द्र निवेशनम् आससादाथ लक्ष्मीवान् राक्षसेन्द्र निवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् आससादात लक्ष्मीवान् राक्षसेन्द्र निवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनम् रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनम् समीक्षमाणो भवनम् चकाशे कपिकुञ्जरः समीक्षमाणो भवनम् चकाशे कपिकुञ्जरः रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनम् समीक्षमाणो भवनम् चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिः द्वारैश्च रुचिरैर्वृतम् विचित्राभिश्च कक्ष्याभिः द्वारैश्च रुचिरैर्वृतम् रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिः द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितम् असंहार्यैः हयैस्यन्दनयायिभिः उपस्थितम् असंहार्यैः हयैस्यन्दनयायिभिः गजास्मितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितम् असंहारैः
मायै चन्दनयायिभिः सिंहव्याघ्रतनुत्राणैः सिंहव्याघ्रतनुत्राणैः दान्तकाञ्चनराजतैः दान्तकाञ्चनराजतैः सिंहव्याघ्रतनुत्राणैः सिंहव्याघ्रतनुत्राणैः दान्तकाञ्चनराजतैः दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः सदा विचरितं रथैः घोषवद्भिर्विचित्रैश्च घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः सदा विचरितं रथैः सिंहव्याघ्रतनुत्राणैः दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं बहुरत्नसमाकीर्णं पराध्यासनभाजनं पराध्यासनभाजनं बहुरत्नसमाकीर्णं बहुरत्नसमाकीर्णं पराध्यासनभाजनं पराध्यासनभाजनं महारथसमावासं महारथसमावासं महारथमहास्वनं महारथमहास्वनं महारथसमावासं महारथसमावासं महारथमहास्वनं महारथमहास्वनं महारथसमावासं महारथसमावासं महारथमहास्वनं महारथमहास्वनं बहुरत्नसमाकीर्णं पराध्यासनभाजनं महारथसमावासं महारथमहास्वनं दृश्यैश्च परमोदारैः दृश्यैश्च परमोदारैः तैस्तैश्च मृगपक्षिभिः तैश्चैश्च मृगपक्षिभिः दृश्यैश्च परमोदारैः दृश्यैश्च परमोदारैः तैस्तैश्च मृगपक्षिभिः तैश्चैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः परिपूर्णं समन्ततः विविधैर्बहुसाहस्रैः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः परिपूर्णं समन्ततः दृश्यैश्च परमोदारैः तैश्चैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् रक्षोभिश्च सुरक्षितम् विनीतैरन्तपालैश्च विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् रक्षोभिश्च सुरक्षितम् मुख्याभिश्च वरस्त्रीभिः मुख्याभिश्च परस्त्रीभिः परिपूर्णं समन्ततः परिपूर्णं समन्ततः मुख्याभिश्च वरस्त्रीभिः मुख्याभिश्च परस्त्रीभिः परिपूर्णं समन्ततः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् मुख्याभिश्च परस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नम् मुदितप्रमदारत्नम् राक्षसेन्द्रनिवेशनम् राक्षसेन्द्रनिवेशनम् मुदितप्रमदारत्नम् मुदितप्रमदारत्नम् राक्षसेन्द्रनिवेशनम् राक्षसेन्द्रनिवेशनम् वराभरणसंह्लादैः वराभरणसंह्लादैः समुद्रस्वननिस्वनम् समुद्रस्वननिस्वनम् वराभरणसंह्लादैः वराभरणसंह्लादैः समुद्रस्वननिस्वनम् समुद्रस्वननिस्वनम् मुदितप्रमदारत्नम् राक्षसेन्द्रनिवेशनम् वराभरणसंह्लादैः समुद्रस्वननिस्वनम् तद्राजगुणसम्पन्नम् तद्राजगुणसम्पन्नम्
मुख्यैश्च वरचन्दनैः मुख्यैश्च वरचन्दनैः तद्राजगुणसम्पन्नम् तद्राजगुणसम्पन्नम् मुख्यैश्च वरचन्दनैः मुख्यैश्च वरचन्दनैः महाजनैः समाकीर्णम् महाजनैः समाकीर्णम् सिंहैरिव महद्वनम् सिंहैरिव महद्वनम् महाजनैः समाकीर्णम् महाजनैः समाकीर्णम् सिंहैरिव महद्वनम् सिंहैरिव महद्वनम् तद्राजगुणसम्पन्नम् मुख्यैश्च वरचन्दनैः महाजनैः समाकीर्णम् सिंहैरिव महद्वनम् भेरी मृदङ्गाभिरुतम् मृदङ्गाभिरुतम् शङ्खघोषविनादितम् शङ्खघोषविनादितम् भेरी मृदङ्गाभिरुतम् मृदङ्गाभिरुतम् शङ्खघोषविनादितम् शङ्खघोषविनादितम् नित्यार्चितम् पर्वहुतम् नित्यार्चितम् पर्वहुतम् पूजितम् राक्षसैः सदा पूजितम् राक्षसैः सदा नित्यार्चितम् पर्वहुतम् नित्यार्चितम् पर्वहुतम् पूजितम् राक्षसैः सदा पूजितम् राक्षसैः सदा भेरी मृदङ्गाभिरुतम् शङ्खघोषविनादितम् नित्यार्चितम् पर्वहुतम् पूजितम् राक्षसैः सदा समुद्रमिव गम्भीरम् समुद्रमिव गम्भीरम् समुद्रमिव निस्वनम् समुद्रमिव निस्वनम् समुद्रमिव गम्भीरम् समुद्रमिव गम्भीरम् समुद्रमिव निस्वनम् समुद्रमिव निस्वनम् महात्मनो महद्वेष्म महात्मनो महद्वेष्म महारत्नपरिच्छदम् महारत्नपरिच्छदम् महात्मनो महद्वेष्म महात्मनो महद्वेष्म महारत्नपरिच्छदम् महारत्नपरिच्छदम् समुद्रमिव गम्भीरम् समुद्रमिव निस्वनम् महात्मनो महद्वेष्म महारत्नपरिच्छदम् महारत्नसमाकीर्णम् महारत्नसमाकीर्णम् ददर्श स महाकपिः ददर्श स महाकपिः महारत्नसमाकीर्णम् महारत्नसमाकीर्णम् ददर्श स महाकपिः ददर्श स महाकपिः विराजमानम् वपुषा विराजमानम् वपुषा गजाश्वरथसङ्कुलम् गजाश्वरथसङ्कुलम् विराजमानम् वपुषा विराजमानम् वपुषा गजाश्वरथसङ्कुलम् गजाश्वरथसङ्कुलम् महारत्नसमाकीर्णम् ददर्श स महाकपिः विराजमानम् वपुषा गजाश्वरथसङ्कुलम् लङ्काभरणमित्येव लङ्काभरणमित्येव सोमन्यत महाकपिः सोमन्यत महाकपिः लङ्काभरणमित्येव लङ्काभरणमित्येव सोमन्यत महाकपिः सोमन्यत महाकपिः चचार हनुमांस्तत्र चचार हनुमांस्तत्र रावणस्य समीपतः रावणस्य समीपतः चचार हनुमांस्तत्र चचार हनुमांस्तत्र रावणस्य समीपतः रावणस्य समीपतः लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहागृहं राक्षसानां गृहागृहम् राक्षसानाम् उद्यानानि च वानरः उद्यानानि च वानरः गृहागृहं राक्षसानां गृहागृहम् राक्षसानाम् उद्यानानि च वानरः उद्यानानि च वानरः वीक्षमाणो ह्यसन्तस्त्रः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः प्रासादांश्च चचारसः वीक्षमाणो ह्यसन्त्रस्तः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः प्रासादांश्च चचारसः गृहागृहम् राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः
संत्रस्तः प्रासादांश्च चचार सः अवप्लुत्य महावेगः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् प्रहस्तस्य निवेशनम् अवप्लुत्य महावेगः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् प्रहस्तस्य निवेशनम् ततोऽन्यत्पुप्लुवे वेश्म ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् महापार्श्वस्य वीर्यवान् ततोऽन्यत्पुप्लुवे वेश्म ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् महापार्श्वस्य वीर्यवान् अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अथ मेघप्रतीकाशम् अथ मेघप्रतीकाशम् कुम्भकर्णनिवेशनम् कुम्भकर्णनिवेशनम् अथ मेघप्रतीकाशम् अथ मेघप्रतीकाशम् कुम्भकर्णनिवेशनम् कुम्भकर्णनिवेशनम् विभीषणस्य च तथा विभीषणस्य च तथा कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः विभीषणस्य च तथा विभीषणस्य च तथा कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः अथ मेघप्रतीकाशम् कुम्भकर्णनिवेशनम् विभीषणस्य च तथा कुप्लुवे स महाकपिः महोदरस्य च गृहम् महोदरस्य च गृहम् विरूपाक्षस्य चैव हि विरूपाक्षस्य चैव हि महोदरस्य च गृहम् महोदरस्य च गृहम् विरूपाक्षस्य चैव हि विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनम् विद्युज्जिह्वस्य भवनम् विद्युन्मालेस्तथैव च विद्युन्मालै सदैव च विद्युज्जिह्वस्य भवनम् विद्युज्जिह्वस्य भवनम् विद्युन्मालेस्तथैव च विद्युन्मालै सदैव च महोदरस्य च गृहम् विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनम् विद्युन्मालै सदैव च वज्रदंष्ट्रस्य च तथा वज्रदंष्ट्रस्य च तथा कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः वज्रदंष्ट्रस्य च तथा वज्रदंष्ट्रस्य च तथा कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः शुकस्य च महावेगः शुकस्य च महावेगः सारणस्य च धीमतः सारणस्य च धीमतः शुकस्य च महावेगः शुकस्य च महावेगः सारणस्य च धीमतः सारणस्य च धीमतः वज्रदंष्ट्रस्य च तथा कुप्लुवे स महाकपिः शुकस्य च महावेगः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म तथा चेन्द्रजितो वेश्म जगाम हरियूथपः जगाम हरियूतपः तथा चेन्द्रजितो वेश्म तथा चेन्द्रजितो वेश्म जगाम हरियूथपः जगाम हरियूतपः जम्बुमाले सुमालेश्च जम्बुमाले सुमालेश्च जगाम भवनं ततः जगाम भवनं ततः जम्बुमाले सुमालेश्च जम्बुमाले सुमालेश्च जगाम भवनं ततः जगाम भवनं ततः तथा चेन्द्रजितो वेश्म जगाम हरियूतपः जम्बुमाले सुमालेश्च जगाम भवनं ततः रश्मिकेतोश्च भवनं रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च सूर्यशस्त्रोस्तथैव च रश्मिकेतोश्च भवनं रश्मिकेतोश्च भवनं
सूर्यशत्रोस्तथैव च सूर्यशस्त्रोस्तथैव च वज्रकायस्य च तथा वज्रकायस्य च तथा कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः वज्रकायस्य च तथा वज्रकायस्य च तथा कुप्लुवे स महाकपिः कुप्लुवे स महाकपिः रश्मिकेतोश्च भवनम् सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा कुप्लुवे स महाकपिः धूम्राक्षस्य च सम्पातेः धूम्राक्षस्य च सम्पातेः भवनं मारुतात्मजः भवनं मारुतात्मजः धूम्राक्षस्य च सम्पातेः धूम्राक्षस्य च सम्पातेः भवनं मारुतात्मजः भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च घनस्य विघनस्य च विद्युद्रूपस्य भीमस्य विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च घनस्य विघनस्य च धूम्राक्षस्य च सम्पातेः भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च शुकनासस्य वक्रस्य शुकनासस्य वक्रस्य शटस्य विकटस्य च षटस्य विकटस्य च शुकनासस्य वक्रस्य शुकनासस्य वक्रस्य शठस्य विकटस्य च षटस्य विकटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः रोमशस्य च रक्षसः ह्रस्वकर्णस्य दंष्ट्रस्य ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः रोमशस्य च रक्षसः शुकनासस्य वक्रस्य षडस्य विकटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः ध्वजग्रीवस्य रक्षसः विद्योन्मत्तस्य मत्तस्य युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वेन्द्रजिह्वानां विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च तथा हस्तिमुखस्य च विद्युज्जिह्वेन्द्रजिह्वानां विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च तथा हस्तिमुखस्य च युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च करालस्य पिशाचस्य करालस्य पिशाचस्य शोणिताक्षस्य चैव हि शोणिताक्षस्य चैव हि करालस्य पिशाचस्य करालस्य पिशाचस्य शोणिताक्षस्य चैव हि शोणिताक्षस्य चैव हि क्रममाणक्रमेणैव क्रममाणक्रमेणैव हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः क्रममाणक्रमेणैव क्रममाणक्रमेणैव हनुमान् मारुतात्मजः हनुमान् मारुतात्मजः करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणक्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु तेषु तेषु महार्हेषु भवनेषु महायशाः भवनेषु महायशाः तेषु तेषु महार्हेषु तेषु तेषु महार्हेषु भवनेषु महायशाः भवनेषु महायशाः तेषां वृद्धिमतां वृद्धिम् तेषां वृद्धिमतां वृद्धिम् ददर्श स महाकपिः
ददर्श स महाकपिः तेषां वृद्धिमतां वृद्धिम् तेषां वृद्धिमतां वृद्धिम् ददर्श स महाकपिः ददर्श स महाकपिः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिमतां वृद्धिम् ददर्श स महाकपिः सर्वेषां समतिक्रम्य सर्वेषां समतिक्रम्य भवनानि समन्ततः भवनानि समन्ततः सर्वेषां समतिक्रम्य सर्वेषां समतिक्रम्य भवनानि समन्ततः भवनानि समन्ततः आससादाथ लक्ष्मीवान् आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् राक्षसेन्द्रनिवेशनम् आससादाथ लक्ष्मीवान् आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् राक्षसेन्द्रनिवेशनम् सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादात लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् रावणस्योपशायिन्यः रावणस्योपशायिन्यः ददर्श हरिसत्तमः ददर्श हरिसत्तमः रावणस्योपशायिन्यः रावणस्योपशायिन्यः ददर्श हरिसत्तमः ददर्श हरिसत्तमः विचरन् हरिशार्दूलः विचरन् हरिशार्दूलः राक्षसीर्विकृते क्षणाः राक्षसीर्विकृते क्षणाः विचरन् हरिशार्दूलः विचरन् हरिशार्दूलः राक्षसीर्विकृते क्षणाः राक्षसीर्विकृते क्षणाः रावणस्योपशायिन्यः ददर्श हरिसत्तमः विचरन् हरिशार्दूलः राक्षसीर्विकृते क्षणाः शूलमुद्गरहस्ताश्च शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः शक्तितोमरधारिणीः शूलमुद्गरहस्ताश्च शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् ददर्श विविधान् गुल्मान् तस्य रक्षः पतेर्गृहे तस्य रक्षपते गृहे ददर्श विविधान् गुल्मान् ददर्श विविधान् गुल्मान् तस्य रक्षः पतेर्गृहे तस्य रक्षपते गृहे शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मान् तस्य रक्षपते गृहे